योगाः तृप्यन्तो राशयः तृप्यन्तो वसुधा तृप्यतो अश्विनो तृप्येता यक्षाः तृप्यन्तो हक्षांश तृप्यन्तो मातरः तृप्यन्तो देवमातरः तृप्यन्तो श्रीः तृप्यतो रुद्राणि तृप्यतो पिशाचाः तृप्यन्तो सुपर्णाः तृप्यन्तो पशवः तृप्यन्तो दानवाः तृप्यन्तो दैत्याः तृप्यन्तो योगिनः तृप्यन्तो विद्याधराः तृप्यन्तो ओषधयः तृप्यन्तो दिग्गजाः तृप्यन्तो देवतागणाः तृप्यन्तो यज्ञाः तृप्यन्तो देवपत्न्यः तृप्यन्तो लोकपालाः तृप्यन्तो अनिरुद्धः तृप्यतो बलदेवः तृप्यतो नारदः तृप्यतो जन्तवः तृप्यन्तो स्थावराणि तृप्यन्तो शनिवार मालाकारण ओम शनकः तृप्यतो सनन्दनः तृप्यतो सनत्सुजातः